अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्या योगं युञ्जन्मदाश्रयः

कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन् वेत्ति तत्त्वतः भूमिरापो नलो वायुः कम् मनो बुद्धिरेव च अहङ्कार इतियं मे भिन्ना प्रकृतिरष्टदा अपरेयम् मितस्त्वन्याम् प्रकृतिं विद्धि मे पराम् जीवभूताम् महाबाहो ययेतम् धार्यते जगत् एतद्योनी भूतानि सर्वाणीत्युपधारय अहम् कृष्णस्य जगतः प्रभव प्रलयस्तता मत्थ परतर नान्य किंचिदस्तीदन मयि सर्विद प्रोतम सूत्रे मनिग रसोह मपसु कौंतेय प्रभास्मी प्रणव प्रणवसर्वेदेशु शब्द के पौरुषमु पुण्यो गंध पृथिव्या जीवनं सर्वभूतेषु तपस्ास्मी तपस्विषु बीजं मां सर्वभूतानां बिद्धिपात्र सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविभर्जितम् धर्मा विरुद्धो भूतेषु कामोऽस्मि भरदर्शभ

दैवी एषा गुणमयी मम माया दुरद्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते न राधमाः माययापहृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मा जना आत्तो आर्तो जिज्ञासुरर्तार्ती ज्ञानी च भरदर्शभ तेषाम् ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानि अहं स च मम प्रियः उधारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्तिथ स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति स दुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्ते न्य तं तं नियममास्ताय प्रकृत्या यो यो यां यां तनुं भक्तः श्रद्धयाचितुमिच्छति तस्य तस्याचलां श्रद्धा तामेव विददाम्यहम् सतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषाम् तद्भवत्यल्पमेतसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्ययम् तमं नाहम् प्रकाश सर्वस्य योगमाया समावृतः मूढो यम् नाभिजानाति लोको मामजमव्ययम् वेदाहम् समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि माम् तु वेद येषाम् त्वन्दगतम् पापम् जानानाम् पुण्यकर्मणाम् ते द्वन्द्वमोहनिर्मुक्ता भजन्ते माम् दृढव्रताः जरामरणमोक्षाय माम् आश्रित्य यतन्ति ये ते ब्रह्म तद्विदु अध्यात्मम् कर्म चाखिलम् धिभूतादिदैवं माम् यज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते वि दुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः